श्री अन्नपूर्णास्तोत्रम् नित्यानन्दकरि वराभयकरि सौन्दर्यरत्नाकरी निर्धूताखिलदोषपावनकरि प्रत्यक्षमाहेश्वरी प्रालेयाचलवंशपावनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी माता अन्नपूर्णेश्वरी नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी मुक्ताहारविडम्बमानविलसद्वक्षोजकुम्भान्तरी काश्मीरागरुवासिताङ्गरुचिरा काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी माता अन्नपूर्णेश्वरी योगानन्दकरिपुक्षयकरि धर्मैकनिष्ठाकरि धर्मैकनिष्ठाकरी त्रैलोक्य रक्षाकरी सर्वैश्वर्य करि तपःफलकरि काशीपुराधीश्वरी देहि कृपावलम्बन करि मातान्नपूर्णेश्वरी कैलासाचलकन्दरालय करी गौरी ह्युमाशाङ्करि कौमारीनिगमार्थगोचर करि ह्योङ्कारबीजाक्षरी मोक्षद्वारकवाटपाटनकरि भिक्षां देहि कृपावलम्बन माता मातान्नपूर्णेश्वरि दृश्यादृश्यविभूतिवाहन करि ब्रह्माण्डभाण्डोदरी लीलानाटकसूत्रखेलन करि विज्ञानदीपाङ्कुरी श्रीविश्वेशमनः प्रसादन काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बन मातान्नपूर्णेश्वरी आदिक्षान्तसमस्तवर्णन शम्भुप्रिया शाङ्करी काश्मीरत्रिपुरेश्वरी त्रिनयनी विश्वेश्वरी शर्वरी स्वर्गद्वारकवाटपाटनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी उर्वी सर्वजनेश्वरी जयकरी माता कृपासागरी नारीनीलसमानकुन्तलधरी नित्यान्नदानेश्वरी साक्षान्मोक्षकरी सदाशुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरि मातान्नपूर्णेश्वरी देवी सर्वविचित्ररत्नरचिता दाक्षायणी सुन्दरी वामास्वादुपयोधराप्रियकरि सौभाग्यमाहेश्वरी भक्ताभीष्टकरि सदा शुभकरि काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बन करि मातान्नपूर्णेश्वरी चन्द्रार्कानलकोटिकोटसदृशी चन्द्रांशुबिम्बाधरी चन्द्रार्काग्निसमानकुण्डलधरि चन्द्रार्कवर्णेश्वरी मालापुस्तकपाशसाङ्कुशधरी काशीपुराधीश्वरी भिक्षान्देहि कृपावलम्बन करि माता अन्नपूर्णेश्वरी क्षत्रत्राणकरि महाभयकरी माता कृपासागरी सर्वानन्दकरि सदाशिवकरि विश्वेश्वरी श्रीधरी दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी अन्नपूर्णेश्वरी अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः भान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयम् इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ अन्नपूर्णास्तोत्रम्